अस्तु मान्याः सर्वेषां स्वागतं। मङ्गलाचरणं कृत्वा अद्यतन सत्रस्य वयम् आरम्भं कुर्मः। ॐ यस्य ज्ञानदया सिन्धो रगाधस्यानघागुणो सेव्यतामक्षयो धीराः सर्षये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः। किं मम शब्दः स्पष्टतया श्रूयते वा मान्याः? आं महोदय, नमस्कारः। सम्यक् श्रूयते। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं वयं स्मरामः। नमस्ते गुरुजी। दशमः पाठः गतपाठः प्रवृत्तः आसीत्। एकादशः पाठः प्रवृत्तः आसीत्। दशदेवयोनयः याः आरब्धाः तत्र पिशाचः गुह्यकः सिद्धः भूतः अमी देवयोनयः इति तत्र अस्माभिः पठितमासीत्। एतेषां विवरणं पठितमासीत्। तत्र समूहे केचन प्रश्नाः पृष्टाः आसन् रजनीशमहोदयेन। तेषां विषये चर्चां कृत्वा झटिति स्पष्टतां प्राप्य अग्रे गच्छामः। मम समयः न लब्धः समूहे, अतः अहम् अत्र अधुना यथामति वदामि। रजनीश महोदय अपि अत्र अस्ति इति अहं चिन्तयामि। आं महोदय, नमस्ते। धन्यवादः। तर्हि पश्यामः किञ्चित्। एतत् टेलिग्राम् दृश्यते मम? दृश्यते महोदय। आम्, भवतः प्रश्नः एवमासन्। पिशाच इति मध्यतालव्यः इति शब्दस्य कः अर्थः? एवम्। मध्यतालव्यः नाम मध्ये तालव्यवर्णः अस्ति यस्य शब्दस्य सः मध्यतालव्यः भवति। यथा अत्र पश्यतु, शा। शा इति पिशाच शब्दस्य मध्ये अस्ति, अतः अत्र मध्ये तालव्यवर्णः अस्ति, अतः पिशाच शब्दः मध्यतालव्यः वर्णः अस्ति इति भावः। इति अस्य प्रश्नस्य उत्तरं पुनः भवता पृष्टम्। अस्मिन् पदे कीदृशः समासः वर्तते? वदामि। अस्मिन् पदे उपपदसमासः एव अस्ति। पिशितम् अश्नातीति पिशाचः। पिशितम् अश्नाति इति अर्थे एव पिशित इति उपपदे सति अशधातोः तत्र अण्प्रत्ययः कृतः। अपि च अशधातोः स्थाने शाच आदेशः, पिशित इत्यत्र शीत इत्यस्य च लोपः प्रशोदरादित्वात् कृतः। तद्विषये च अस्माभिः चर्चा कृता। तर्हि भवतः प्रश्नद्वयस्य समाधानं जातम्? महोदय, मम प्रश्नस्य आशा अस्ति महोदय, मध्य तालव्य इति यस्य पदस्य कः समासः? बहुव्रीहि समासः अस्ति महोदय। आम्, उक्तं खलु। अस्तु अस्तु महोदय। महोदय, किमर्थम् अत्र मध्ये तालव्य इति पङ्क्ति दत्तः महोदय? पिशाच इत्यस्य तालव्यषकारः तु अस्ति एव महोदय, श्रूयते अपि। आम्, नाम कश्चन विशेषकारणेन दत्तः महोदय? स्पष्टप्रतिपत्त्यर्थम्। कदाचित् तत् अस्तु अस्तु मूर्धन्यं वा दन्त्यं वा न चिन्तयेयुः इति तावदेव। अस्तु महोदय। क्वचित् कानिचन वचनानि स्पष्टतार्थमपि उच्यन्ते, एवं खलु। अग्रे भवता उक्तं पिशित अश् अण्, पिष्य अच् अण् कृत्वा
पिश आच् भवितुम् अर्हति। तथापि कथञ्चित् पश्यतु, यदा एकं कार्यं तु अस्ति, यदि भवान् एवं वदति तर्हि पिशति इत्यत्र ति एतस्य लोपः करणीयः भविष्यति। अपि च अश् स्थाने अच् इति आदेशः करणीयः भविष्यति। किमपि तु करणीयं भविष्यति। अतः तथा वा एवं वा कथञ्चित् वा वृषोदरादिगणे अस्य निवेशं कृत्वा सिद्धिं कर्तुं शक्नुमः। अश् धातोः स्थाने शाच आदेशं कृत्वा पिशति इत्यत्र पिशित इत्यत्र शीत इति भागस्य लोपं कृत्वा अपि रूपसिद्धिः भवितुम् अर्हति। वृषोदरादिगणे यदा एषः शब्दः प्रविष्टः तर्हि तु तदनन्तरं वयं तस्य कथञ्चिदपि आकारं निर्मातुम् अथवा रूपं निर्मातुं वयं स्वतन्त्राः, क्लेशः नास्ति। सम्यक्। अस्तु महोदय। अग्रे गच्छत्। सिद्धः इति व्याख्याने हिंसा संराद्धौ इति अर्थे दृश्यते। प्रायः केवलः संराद्धौ इत्यर्थं पश्यामि। पाठान्तरः अस्ति वा? आम्, अस्मिन् विषये भवान् एतत् जानातु। धातूनाम् अर्थकथने एव पाठभेदः इति न, धातूनां परिगणने अपि पाठभेदः अस्ति। माधवीया धातुवृद्धिः एका अस्ति, पाणिनीया धातुवृत्तिः एका अस्ति, अन्येषां वैयाकरणानामपि भिन्नाः भिन्नाः धातवः दृश्यन्ते। केचन धातवः तादृशाः सन्ति ये धातुपाठे न सन्ति, सूत्रेषु सन्ति, ते सौत्राः धातवः भवन्ति। एवमपि अस्ति। एवमेव तेषाम् अर्थे अपि पाठभेदाः पर्याप्ताः दृश्यन्ते। अतः कदाचित् भानुजी दीक्षित महोदयस्य सविधे तथा पुस्तकं स्यात्, यत्र हिंसा संराद्धौ इति पाठः स्यात्, अतः सः तथा लिखितवान्। आधुनिके समये क्वचित् कस्मिंश्चित् पुस्तके हिंसार्थः न लिखितः स्यात्, एवमपि भवितुमर्हति। अतः पाठभेदाः सम्भवन्ति, क्लेशः नास्ति। अस्तु महोदय। सम्यक्। अग्रे आगच्छति। भूतः, अत्र भूति इति प्रातिपदिकं कथं सिद्ध्यति? भूतक्तिन् अथवा भूतक्तिच्। सम्यक् पश्यतु, वस्तुतः भूतिशब्दः क्तिन् इत्यनेन अपि सम्भवति, क्तिच् इत्यनेन अपि सम्भवति, परन्तु अर्थे किञ्चित् भेदः भवति। तत्र भावार्थे क्तिन् प्रत्ययः भवति, यथा मतिः, बुद्धिः, परन्तु क्तिच् प्रत्ययः यः अस्ति तत्र आशीर्वादार्थः अपि एकः भवति। दर्शयामि, पश्यतु। यदि भवान् एतत् सूत्रं पश्यति, क्तिच् क्तौ च संज्ञायाम्, अत्र पश्यतु, क्तिच् क्तौ च संज्ञायाम्, यद्यपि तत्र भूति इति शब्दः एव साधितः अस्ति। अत्र पश्यतु, कौमुदीं पश्यतु अथवा काशिकां पश्यतु। आशिषि इत्येव किमुक्तम्? आशीर्वादः अपेक्षितः, आशंसना अपेक्षिता। आशिषि विषये धातोः क्तिच् क्तौ प्रत्ययौ भवतः समुदायेन चेत् संज्ञा गम्यते, संज्ञा अपि अपेक्षितः, आशीर्वादः अपि अपेक्षितः। अतएव पश्यतु, तनुतात् इति तन्तिः, सनुतात् इति सातिः, भवतात् इति भूतिः। भवतात् इत्यत्र तातङ् अस्ति लोट् लकारे, सः अपि आशीर्वादार्थे एव भवति। तुह्योस्तातङ्गाशिष्यन्यतरस्याम् इत्यनेन। अतः यदि तु भूति शब्द विषये आशीर्वाद विवक्षा अस्ति, संज्ञा अपि अस्ति, तर्हि क्तिच् प्रत्ययेन साधयामः। यदि आशीर्वाद प्रसंगः नास्ति, संज्ञा प्रसंगोऽपि नास्ति, तर्हि सामान्यतया क्तिन् प्रत्ययेन अपि भावे क्तिन् प्रत्ययं कृत्वा भूति शब्दस्य सिद्धिः भवितुम् अर्हति। क्तिन् प्रत्ययान्तः अयं शब्दः साधयितुं न शक्यते इति अपि नास्ति। हा, आशीर्वादः इति अर्थः तत्र न भविष्यति तावदेव क्तिन् पक्षे। क्तिच् पक्षे तु आशीर्वादार्थः भवति।
अतः एवं उभयथा अपि अस्य रूपसिद्धिः द्रष्टुं शक्या, परन्तु अणिमादयः सिद्धयः याः ये परिगणिताः तत्र भूतिः इत्यपि यः अस्ति या अस्ति सा भूतिः क्तिच् प्रत्ययान्ततया एव व्युत्पादिता दृश्यते कोशेषु। परन्तु अत्र एकं विषयं पश्यामि अहं। यथा भवान् भूतिविषये अत्र दर्शितवान् खलु, तत्र एतत् प्रेषितवान् भूतः इत्यस्मिन् विषये तत्र आदौ किमुक्तं, प्राप्ते वित्ते इष्टं प्राप्नोति, शिरुसंवादः कर्तव्यः, सिद्धिः अस्य अस्ति, भूतिः अस्य अस्ति इति। इदानीं तत्र कल्पद्रुमे एका व्युत्पत्तिः उक्ता, भवति अनया इति भूतिः। कल्पद्रुमः यद्यपि भवतां सविधे स्यादेव, भवद्भिः दृष्टः अपि स्यात्, भवन्तः द्रष्टुं शक्नोति। भवति अनया इति भूतिः इति विग्रहः तत्र मया क्वचित् दृष्टः। प्रत्ययः कल्पद्रुमकारेण क्तिच एव उक्तः अस्ति। वस्तुतः यदि क्तिच् प्रत्ययः उक्तः तर्हि भवतात् इति भूतिः, एवं खलु विग्रहः वक्तव्यः आशीर्वादपरतया, परन्तु तथा विग्रहः कृतः न दृश्यते कल्पद्रुमे। अतः भवति अनया इति भूतिः यदि सः कथयति तर्हि सः विग्रहः सम्यक् न स्यात्, भवतात् अथवा भवतु एवं विग्रहः करणीयः। अतः पश्यामः अत्र भूतिशब्दः अन्यत्र अमरकोशे भानुजिदीक्षितेन क्तिच् प्रत्ययान्ततया व्युत्पादितः अस्ति वा क्तिन् प्रत्ययान्ततया व्युत्पादितः अस्ति वा इत्यस्मिन् विषये द्रष्टव्यं। तत्र सद्यः तु तदेव उक्तवान् अहं, सप्रमाणं ससूत्रम् उक्तवान्, संज्ञार्थः आशीर्वादार्थश्च यदि विवक्षितः अस्ति तर्हि क्तिच् प्रत्ययेनैव भूतिशब्दः व्युत्पादनीयः। यदि तु सामान्यतया भावार्थः भूधातोरपेक्षितः तर्हि तु क्तिन् प्रत्ययान्ततया अपि भूतिशब्दः साधयितुं शक्यते इति महोदय। सम्यक्? अस्तु महोदय। अपरत्र भवता उक्तं प्राप्ते वित्ते देव्योऽन्यन्तरेषु न इति एकक्षणम्। भूत इति शब्दः नपुंसी दृश्यते, निर्दिश्यते। नपुंसी इति प्रयोगः असाधुः अस्ति, नपुंसके इति वक्तव्यं। पुंसी एव साधुप्रयोगः भवति। अस्तु, निर्दिश्यते तृतीयखण्डे, किन्तु व्याख्याने एका पङ्क्तिः वर्तते, प्राप्ते वित्ते देवयोऽन्यन्तरेषु, अस्याः कः अभिप्रायः? कस्मिन् व्याख्याने एतत्, कस्य श्लोकस्य व्याख्यानविषये कथयति भवान्? अत्रे महोदय अधो अधो यः अहं भवता प्रेषितमस्ति वा? आम् एकक्षणं पश्यामि आम्, पश्यामि, अत्रैव तत्रैव महोदय अत्रैव पश्यामि। रेखाङ्कित अपि कृतं महोदय। शङ्काधानं, शङ्कासमानं, आम् एतस्मिन् इमेज् मध्ये वा? न न अग्रिमं अन्य मध्ये, महोदय। आम् आम् अग्रिमं। अत्र अस्ति, अत्र अस्ति। आम् अत्र अत्र पश्यतु। अत्रैव महोदय। भूतं क्षमादौ पिशाचादौ क्लीबं त्रिषु चित्ते प्राप्ते वित्ते समय सत्ये। हाँ, प्राप्ते वित्ते समय सत्ये देवयोन्यन्तरेषु न। नाम अस्याः पङ्क्तेः कः अभिप्रायः इति भवान् ज्ञातुम् इच्छति वा? आम् आम् महोदय, यतोहि भवान् एव उक्तवान् न महोदय, भूत् इति पुल्लिङ्गे अस्ति। हाँ हाँ हाँ। अत्र महोदय भूतम् इति दत्तम्। अमरसिंह कोशे अपि भूतम् इति न न, नपुंसि परन्तु अर्थान्तराणि अपि उक्तानि खलु, पश्यन्तु। भूतं क्षमादौ पिशाचादौ जन्तौ क्लीबं त्रिषु चित्ते, त्रिषु चिते, त्रिषु उचिते, नाम त्रिषु, अत्र पश्यन्तु, भूतम् इति यद् नपुंसकलिङ्गपरतया अत्र निर्दिष्टम् अस्ति तत् क्षमादौ, क्षमा भवति पृथ्वी, पिशाचादौ, जन्तौ, जन्त्वर्थे, क्लीबया नाम क्लीबे अर्थात् नपुंसकलिङ्गे भवति। त्रिषु उचिते, उचितार्थे त्रिषु अपि लिङ्गेषु भवति। प्राप्ते वित्ते नाम प्राप्तं किमपि अस्ति, अथवा वित्तं धनार्थः अस्ति, समः तुल्यार्थः अस्ति, सत्यं सत्यार्थः अस्ति, देवयोन्यन्तरेषु नाम अन्याः अपि यदि काश्चन देवयोन्यः सन्ति तेषु अर्थेषु न अर्थात् पुल्लिङ्गे भवति। न अर्थात् पुल्लिङ्ग, न नरौ नरः पुल्लिङ्गे भवति इति अर्थः।
अस्याः पङ्क्तेः। अतः भिन्नभिन्नेषु अर्थेषु भूतशब्दस्य भिन्नभिन्नार्थाः भवितुमर्हन्ति, क्लेशः नास्ति महोदय। अस्तु। इत्युक्ते महोदय अत्र न इत्यस्य पदस्य को अर्थः? नाम नरः, नृ शब्दः भवति खलु, नृ न नरौ नरः, न अर्थात् पुल्लिङ्गः नरः इति भावः। अस्तु अस्तु। इत्युक्ते प्राप्ते वित्ते समे सत्ये देव योनि इत्यर्थे भूत इति शब्दः पुल्लिङ्गे इति वित्ते अस्ति। कथयति, परन्तु एषा पङ्क्तिः व्याख्यायाः एव वा अथवा ब्रैकेट् मध्ये किमर्थम् एषा पङ्क्तिः कृता इति द्रष्टव्यम्। न वस्तुतः हा इति द्रष्टव्यं, तदेव द्रष्टव्यम्। अथ मुकुटस्य खण्डनम् अस्ति वा इति, भू प्राप्तौ गत्यर्थः, न न न, खण्डनविषयः अग्रे आगतः। इतः ब्रैकेट् अत्र आरब्धं खलु, भूत इति ब्रैकेट् कुत्र समाप्तं, भूप्राप्तौ चुरादि इति। हम्म। हा, प्रायः मुकुटस्य खण्डनमस्ति महोदय, तत् सिद्धान्तः नास्ति इति मम भाति। भूतं क्षमादौ पिशाचौ पिशाचादौ इत्यतः आरभ्य भूप्राप्तौ गत्यर्थः कर्मणि इति एकः कश्चन मुकुटः अस्ति आचार्यः, सः अपि अमरकोशस्य व्याख्यानं लिखितवान्। तस्य किमपि खण्डनप्रसङ्गः अस्ति, मया गतपाठे अपि उक्तमासीत्। सुधाव्याख्या नाम प्रतिपादकग्रन्थः, व्याख्याग्रन्थः अपि अस्ति, परन्तु खण्डनग्रन्थः अपि अस्ति एषः। अतः एषु विषयेषु अस्तु सामान्यतः चिन्तनं करणीयं, कर्तुं शक्यते, परन्तु खण्डनमण्डनपरतया अपि पठन्तु यथा कालः यदि अस्ति भवतां सविधे कालः, परन्तु बहु किमपि एतैः विषयैः न सिद्ध्यति। किं वदति भवान् महोदय? महोदय इत्युक्ते तात्पर्य किम्? भूतम् इति मूलतः नपुंसक शब्दः महोदय। पश्यतु, भूतशब्दः तु विशेष्यनिघ्नः भवितुमर्हति। हाँ तत्तु सत्यं महोदय। न भूतो न किन्तु भविष्यति, न भूतं विशेषनिघ्नतया अस्य परिगणनं कर्तुं शक्यते। खण्डे अपि महोदय अस्य व्याख्यानं अ, दृश्यते। हा, हा, किम्? अ, एषा एव पङ्क्ति तत्रापि महोदय। तर्हि स्यात्, कदाचित् ग्रन्थस्य पङ्क्तिः स्यात्, व्याख्यापरतया स्यात्। अग्रे यदा भूतशब्दः आगच्छति तदा विस्तरेण चर्चयिष्यामः। अधुना अस्तु। किन्तु किन्तु सद्य महोदय भूत इति त्रिषु लिङ्गेषु वर्तते महोदय। सद्यः तु अत्र मूले पङ्क्तिः का अस्ति, देवयोनिषु एषः शब्दः पठितः खलु। अत्रापि महोदय नपुंसकलिङ्ग इत्येव हा, दृश्यते। वयम् अत्र अमरकोशे कस्मिन् प्रसङ्गे स्म, देवयोनिपरकतया श्लोकः कः पठितः अस्माभिः अत्र पश्य। भूतः अत्र पुल्लिङ्गे दृश्यते खलु साक्षात्, सिद्धः भूतः अस्तु अमि। तर्हि कः सन्देहः अधुना? न अन्यत्र न हा, अन्यस्मिन् अर्थे यदा आगमिष्यति तदा द्रक्ष्यामः। देवयोन्यर्थे पुल्लिङ्गे अस्ति एव खलु श्लोके साक्षात्। अस्तु अस्तु महोदय, अस्तु धन्यवादः महोदय। तावदेव, बहु चिन्तनम् अस्तु अधुना न करणीयं, यदा अग्रे आगमिष्यति पश्यामः। हा, अस्तु अतिरिक्त महोदय। अर्थः कः, इतोपि के अर्थाः भवितुम् अर्हन्ति, किं किं लिङ्गं भवितुम् अर्हति, भवतां सविधे समयः अस्ति चेत् पश्यन्तु, क्लेशः नास्ति। सम्यक्। अधुना अस्तु अस्तु एतावदेव अस्तु। विचार्य अग्रे गच्छामः। सम्यक्। धन्यवादः महोदय, धन्यवादः। अस्तु, इदानीं द्वादशस्य पाठस्य आरम्भः भवति। तत्र असुरनाम्नां विषये चर्चा क्रियते। 10 असुरनामानि इति अस्ति। हा, असुरा दैत्यदैतेया तनुजेन्द्रारिदानवाः शुक्रशिष्यादितिसुताः पूर्वदेवासुरद्विषः इति। समीचीनं। तत्र असुर शब्दः, दैत्य शब्दः, दैतेय शब्दः, तनुज शब्दः, इंद्रारी, दानव, शुक्र शिष्य, दिति सुत, पूर्वदेव, सुरद्विष, सुरद्विषः, एते शब्दाः दैत्यार्थे प्रयुक्ताः वर्तन्ते। पश्यामः अत्र क्रमशः व्याख्याता किं कथयन् अस्ति इति। अत्र आगच्छति।
हाँ, अस्यन्ति क्षिपन्ति देवान् इति असुराः। असुक्षेपणे इति भवति खलु धातु। तर्हि देवान् ये अस्यन्ति नाम क्षिपन्ति, क्षेपणं कुर्वन्ति ये, केषां देवानां, ते असुराः भवन्ति। तर्हि असुक्षेपणे इति धातोः असेरुरन्, क्षणमिकं लेखनीं स्वीकरोमि। लेखनी अत्र अस्ति, डिजिटल् लेखनी। हा, अस्तु। तर्हि उणादिसूत्रमस्ति असेरुरन्, अनेन सूत्रेण उरन् इति प्रत्ययः। अस् उरन्, उरन् एतस्य नकारस्य इति संज्ञा भवति, उरा इति अवशिष्यते। अस् उरा असुरा इति शब्दः सिद्धः भवति। सुरविरुद्धत्वाद्वा नाम न सुरः असुरः इत्यपि भवति। नाम साक्षात् एकः अस् धातुः अस्ति, तस्मात् अस् इति धातोः अस् उरन् प्रत्ययः कृतः, तथा अपि असुरशब्दः सिद्धः भवति। सुरविरुद्धत्वात् नाम सुरविरोधः भवति तेषाम् इति विग्रह यदि स्वीकरणीयः तर्हि नये तत्पुरुषसमासः अत्र अङ्गीकरणीयः। तर्हि न सुरः असुरः तावदेव। तर्हि न सुरः असुरः इति यदि वदामः तर्हि सुरशब्दस्यापि तत्र निर्वचनं क्रियते। यद्यपि सुरशब्दः अग्रे पठितः स्यात् तदा तस्य निर्वचनम् अन्यत्रापि भवितुमर्हति, परन्तु सुष्ठु राति अथवा ददाति यः सः सुरः भवति। तर्हि सु इति उपपदे रा धातोः कप् प्रत्यये सति सुर इति शब्दः सिद्धः भवति। प्रायः देवनामा नामसु पूर्वम् अस्माभिः सुरशब्दः पठितः इति स्मरामि। तत् एवं रीत्या अत्र अस्य व्युत्पत्तिः ज्ञातव्या, प्रकारद्वयेन ज्ञातव्या। अस् धातोः साक्षात् उरन् प्रत्ययं कृत्वा अथवा न सुरः असुरः इति एवं रीत्या अपि असुरशब्दस्य सिद्धिः कर्तुं शक्यते। क्वचित् पाठभेदः अपि दृश्यते। आसुर, आसुरः अपि असुरः एव भवति। तद् व्याख्याता कथयति, किं कथयति? प्रज्ञाद्यणी आसुराश्च, प्रज्ञादिभ्यश्च इति एकः गणः अस्ति। कुत्र? तद्धितेषु। तत्र असुरशब्दः असुरशब्दस्य पाठः मन्यते। अतः असुरशब्दात् तत्र अण् प्रत्ययः भवति स्वार्थे। नाम असुरः एव आसुरः। असुरशब्दात् अण् प्रत्ययः यदि क्रियते तर्हि असुर अण् आदिवृद्धिः भवति। आसुर अ आसुर इति रूपं सिद्धं भवति। अन्यः अपि कश्चन प्रकारः उच्यमानः अस्ति। असुषु रमन्ते इति अपि असुरः भवति। असुषु तर्हि असु शब्दस्य तु वस्तुतः प्राणः इत्यपि अर्थः भवति। अतः तेषु प्राणेषु ये रमन्ते तेपि असुराः भवन्ति। अत्र अन्येभ्योऽपि दृश्यते इति वार्तिकेन डप् प्रत्ययः भवति। असु उपपदपूर्वकात् रम् धातोः डप् प्रत्ययः भवति। सर्वे जनाः रमन्ते एव खलु महोदय? के असुषु के असुषु रमन्ते वा? सर्वे जनाः रमन्ते एव खलु? हाँ, सर्वे जनाः रमन्ते, परन्तु तदेव अत्र कया विवक्षया उक्तं स्यात्? नाम अन्येषां प्राणापहारे रमन्ते वा? असुराः तादृशापि भवन्ति खलु। नाम आम् असुषु आम् नाम प्राणेषु रमन्ते तर्हि कदाचित् एषः लाक्षणिकः प्रयोगः अपि भवितुमर्हति, अथवा लाक्षणिकी व्युत्पत्तिः अपि भवितुमर्हति यत् असुषु रमन्ते। नाम यदि प्राणेषु सर्वे रमन्ते, देवाः अपि रमन्ते, तत् सत्यं, परन्तु कदाचित् अन्येषां प्राणापहाररूपेण रमन्ते वा, एवमपि असुराः भवितुमर्हन्ति। अतः तादृशी वा न इति न विवक्षः। न हा? न एव खलु उत्तरमत्र। हा, हा, तथा
न परन्तु असुराः ये सन्ति ते Playing with pranas. किमिति किमिति पुनः वदतु। Playing with pranas. अच्छा अच्छा तथा प्लेयिङ्ग् इति वा Uh, प्राणैः सह क्रीडां कुर्वन्ति इत्यपि भवितुम् अर्हति। यथा तर्हि क्रीडा नाम तेषां तदेव तेषां पीडनं मारणम् अथवा किमपि तथा स्यात्। इतोपि इतोपि यूनिक् अर्थः चिन्तयितुं शक्यते, मया तु सामान्यतया उच्यते। अथवा व्याख्यात्रा यः व्युत्पत्तिप्रकारः उक्तः तत्र समन्वयानार्थं चिन्तनं क्रियते, इतोपि अत्र चिन्तनं भवितुमर्हति। अस्तु, तर्हि असुरशब्दः एवं बहुविधप्रकारैः व्युत्पादितः भवितुम् अर्हति इति कथयति एषः। ततः दितेः अपत्यानि, द्वितीयः शब्दः दैत्यशब्दः। दितेः अपत्यानि दैत्याः, अदितेः अपत्यानि आदित्याः अर्थात् देवाः। सः शब्दः पूर्वं पठितः खलु, साक्षात् तस्य विपरीतम् अस्ति। तर्हि दिति शब्दात् दित्यदित्या दित्युत्तरपदाण्यः अनेन सूत्रेण ण्यप्रत्ययः भवति। दिति ण्य, णित्वात् आदिवृद्धिः भवति। दि इत्यत्र विद्यमानस्य दकारोत्तरवर्तिनः इकारस्य ऐ इति वृद्धिः जायते। दैति यस्येति च इत्यनेन इकारस्य लोपः भवति। दैत य दैत्य विभक्तिकार्यं कुर्मश्चेत् दैत्यः इति रूपं सिद्धं भवति। राक्षसाः एव। ततः दैतेय इत्यपि अस्ति विषयः। पूर्वं भवन्तः स्मरेयुः भवन्तः आदितेय शब्दः अपि साधितः खलु, तद्वत् दैतेय इति अपि शब्दः सिद्धः भवति। कथम् इति चेत् अत्र पश्यन्तु, नीषन्तात् स्त्रीभ्यो ढक् नाम दिति इति ईकारान्तः शब्दः अपि अस्ति नीष् प्रत्ययान्तः। सम्यक्, तत्र कृतिकारादत्तिनः इति वार्तिकेन दिति इति शब्दात् नीष् इति प्रत्ययः भवति। अतः दीर्घः ईकारान्तः शब्दः अपि लभ्यते साक्षात् तथैव यथा रात्रिः इति ह्रस्व ईकारान्तः अपि भवति, रात्री इति दीर्घः ईकारान्तः अपि शब्दः साधु भवति रात्र्यर्थे। एवं दिति इति ह्रस्व इकारान्तः शब्दः अपि अस्ति, दिति इति ङीष् प्रत्ययान्तः अपि शब्दः अस्ति। अतः तादृशात् ङीषन्तात् अत्र स्त्रीभ्यो ढक् इत्यनेन ढक् प्रत्ययः क्रियते अपत्यार्थे। अतः दैति ढक्, ढकः ढ अवशिष्यते, तस्य ढकारस्य स्थाने एय इति आदेशः भवति आयनेयिनीयः फडगजगां प्रत्यादिनाम् इत्यनेन। अतः दैति दैति एय दैत एय दैतेय इति रूपं सिद्धं भवति। सम्यक्, विभक्तिकार्यं कुर्मश्चेत् असुरा दैत्य दैतेय एतानि रूपाणि अत्र सिद्धानि भवन्ति। अग्रे शब्दः अस्ति धनुज, धनुज इति शब्दः अस्ति अग्रे। सम्यक्, तर्हि अत्र कथयति किं पश्यन्तु, धनोः धनौ वा जाताः इति कथयति। धनोः नाम धनोः सकाशात्, धनौ वा जाताः नाम धनोः मध्ये वा उत्पन्ना। धनुः कश्यप पत्न्याः नाम भवति इति ऐतिह्यम् अस्ति। सा दक्षकन्या भवति, दानवानां च माता भवति इति त्रिकाण्ड शेषकोशे अस्ति इति शब्दकल्पद्रुमेण तत्र विवरणं लिखितम् अस्ति। नाम कश्यप महर्षेः पत्नी सा दक्षस्य कन्या अपि च दानवानां माता अपि जाता। एवमस्ति। तर्हि धनु इति शब्दात्, धनु इति उपपदात् जनधातो, धनौ जातः, जनधातोः सप्तम्यां जनेर्डः इत्यनेन सूत्रेण अपि च पञ्चम्यां जातो इति द्वाभ्यां सूत्राभ्याम् अत्र ड प्रत्ययः विधीयते। अतः धनु
जन् ड ड एतस्य अ अवशिष्यते, टेः इत्यनेन अन् इत्यस्य लोपः भवति। दनुज अ दनुज, ततः विभक्तिकार्ये कृते दनुजः इति प्रयोगः सिद्धः भवति। समीचीनम्, एवमस्ति। अग्रे श्लोके पश्यन्तु, शब्दः अस्ति इन्द्रारिः। इन्द्रारि शब्दः अस्ति। अस्य विग्रहम् अत्र पश्यन्तु, किम् उक्तवान् व्याख्याता। इन्द्रस्य अरयः, इन्द्रारयः भवन्ति। तर्हि तत्र इन्द्र शब्दे तु इति परमेश्वर्य इति धातुः भवति, तस्मात् रन् प्रत्ययः भवति, धातोः नुमागमः भवति। इन्द्र इन्द्र इति शब्दः सिद्धः भवति। इन्द्रः नाम देवमुख्यविशेषः। एवं अरिशब्दः यद्यपि अग्रे आगमिष्यति अरिशब्दः अपि, परन्तु तदेव ऋ गतौ इति धातोः इन् इति प्रत्ययं कृत्वा धातोः गुणादिकं कृत्वा अरिशब्दः सिद्धः भवति। अतः इन्द्रस्य अरिः इन्द्रारिः। एवमेव एकं नाम भवन्तः अपि निर्मातुं शक्नुवन्ति। देवस्य अरिः देवारिः अपि दानवः। अतः अमरकोशे ये शब्दाः लिखिताः वर्तन्ते ते एव शब्दाः भवन्ति, ततोपि अधिकाः पर्यायवाचकाः शब्दाः न भवितुमर्हन्ति इति न, इति कुत्रापि न, अन्येपि शब्दाः भवितुमर्हन्ति। अस्माकं निर्माणकौशलम् अपेक्षितं तावदेव। अग्रे पश्यन्तु किमुक्तं। दानवशब्दः अस्ति अधुना मूले, दानवशब्दः। तर्हि तत्र दनोः अपत्यानि इति कथयति। पूर्वं दनोः जाताः एवं खलु इति विग्रहः कृतः। कुत्र? दनुज इति। तत्र दनु उपपदपूर्वके जनधातुः स्वीकृतः, जनि प्रादुर्भावे इत्यर्थः। दनोः अपत्यानि इत्यर्थे दनु इति शब्दात् तस्यापत्यम् इत्यनेन सूत्रेण अपत्यार्थकः अण् इति प्रत्ययः भवति। दनु अण् आदिवृद्धि भवति, दकारोत्तरवर्जनः अकारस्य स्थाने आकारः भवति। दानु अ और गुणः इत्यनेन उकारस्य ओकारः भवति। दानो अ तदनन्तरम् अवादेशः भवति। दानव अ मेलनेन दानव इति प्रयोगः सिद्धः भवति। तत्र विभक्तिकार्ये कृते दानवः इति रूपं च सिद्धं भवति। सम्यक्। मूले पश्यन्तु अन्यः। महोदय अत्र स्त्रीलिङ्गे आम्, स्त्रीलिङ्गे अत्र नामपदमस्ति खलु तनुजा इति। अत्र तनु इत्युक्ते शरीरे एव, शरीरे आगतवती इति तनुजा इति अर्थम् अस्ति खलु। एतदेव स्वीकुर्मः खलु। अत्र धनुजा इति अस्ति चेत् अत्र दानवः विषये गच्छति खलु। एतत् समीचीनं नास्ति आमां, खलु। यदि कस्याश्चित् स्त्रियः नाम तनुजा इति अस्ति तर्हि हम्म। तनोः जाता इति। प्रथमतकारः एव अत्र उपयोगं कुर्मः खलु। प्रथमतकारः एव तवर्गस्य तनुजा इति। तवर्गस्य प्रथमः यदि अस्ति, एतदेव समीचीनं खलु महोदय। एवं रीत्या व्युत्पत्तिः वक्तुं शक्यते। मम यदि कस्याश्चित् किमिति वदतु। बन्धुजनविषये अत्र मम पुत्री सह पश्यति, तस्य नाम तु तनुजा इति। अत्र अन्ये सर्वे धनुजा धनुजा इति उक्तवन्तः। तथा न एतत् करणीयं। समीचीनं नास्ति। दुष्ट अर्थः भवति। हा, भवती भवती कुतः भवती आं मलयाळी महोदय। देशीया तु नास्ति खलु। अहं चेन्नै मध्ये वसामि। भवती मूलतः तमिळ्नाडु देशीया वा मलयाळी देशीया? तमिळ्नाडु एव, तमिळ्नाडु एव। मलयालदेशे कुम्भकोणं, मायावरं। मलयालदेशे मलयालदेशे तकारस्य दकारमेव वदन्ति। तमिळ्नाडु मध्ये तु तथा मया न लक्षितं, कर्णाटके अपि तथा, आमामाम्, आन्ध्रे आं अपि महोदय। तथा नास्ति। मलयालदेशे तकारस्य दकारं वदन्ति। अतः भवतु, परन्तु तसः अत्यन्तं दुष्टार्थः तत्र भवति यदि धनुजा। आं महोदय। अतः तत्र तवर्ग प्रथम महोदय एकनिमिषं, धनु इति पत्नी अस्ति कश्यपः। कश्यपस्य पत्न्याः नाम धनु एव। हा, तत्सत्यं। दिति अदिति धनु बहवः पत्नी सन्ति।
सत्यं बह्व्यः पत्न्यः सन्ति, परन्तु इदानीं दनुजशब्दः वानरार्थे रूढः अस्ति खलु, यतः या कश्यपस्य पत्नी अस्ति दनुः, सा कान् उत्पादितवती? राक्षसान् दानवान् एवम् दानवान् एवम्। अतः वयं यदि अधुना अतनलोके अपि यदि कस्यचन दनुजा इति नामकरणं स्थापयेम, तर्हि तत्र विपरीतार्थः भवति, राक्षसी इति अर्थः भविष्यति। अतः तनुजा इति सम्यक् अस्ति, तवर्गप्रथमः तकारः तु साधु, तत्र क्लेशः। हम्म, हम्म। अत्र एतत् विषये विचारः अभवत् एव, अतः एव मम प्रश्नः अत्र आसीत्। बहु अस्तु धन्यवादः महोदय। अस्तु महोदय, अस्तु। अग्रे अस्ति शुक्रशिष्याः। पश्यन्तु, अत्र उक्तं खलु शुक्रस्य शिष्याः इति अस्ति। तर्हि किमपि नास्ति, शुक्रस्य शिष्याः, शुक्रशिष्याः, अत्र षष्ठी तत्पुरुषः अस्ति, अन्यत् किमपि नास्ति। शुक्रशब्दः अपि अग्रे आगमिष्यति, तदा तस्य व्युत्पत्तिमपि पश्यामः। अन्यथा यद् शुच धातोः रन् प्रत्यये सति शुक्रशब्दः साधितः दृश्यते कोशेषु। शिष धातोः एतिस्तुषास् ऋदुदुषः क्यप् इत्यनेन क्यप् प्रत्ययं कृत्वा शिष्यशब्दः साधितः दृश्यते। यदा गमिष्यति तदा चिन्तयिष्यामः। अधुना तु अत्र सामान्यतया समासविचारः क्रियते चेदपि पर्याप्तं। शुक्रशिष्याः। दितिसुताः। दिति शब्दविषये अस्माभिः चिन्तनं कृतमेव। देवमाता, क्षन्तव्य, राक्षसानां माता दितिसुताः। तर्हि दितेः ये सुताः, सुताः नाम पुत्राः, अपत्यानि ये सन्ति ते दितिसुताः वर्तन्ते। सुतशब्दश्च तत्र सुधातोः क्तप् प्रत्ययं कृत्वा सिद्धः भवति। समीचीनम्। अग्रे उक्तं पूर्वदेवाः। अत्र किञ्चित् रुचिकरः विचारः अस्ति। पश्यन्तु, सूरद्विषविषये अपि पश्यामः। पूर्वदेवाः, अत्र पश्यन्तु व्याख्यातः किं कथयति। पूर्वे च ते देवाश्च। अरे वाह, नाम एतेपि पूर्वं कदाचित् देवाः एव भवन्ति स्म, दुष्टानि कर्माणि कृत्वा कदाचित् राक्षसाः जाताः इति। सम्यक्। अपि च यद्वा पूर्वं देवाः, नाम पूर्वं देवाः तदेव वदन्नस्ति अत्र। पश्यन्तु, पूर्वं देवाः अन्यायाद्धिदेवत्वाद् भ्रष्टाः। पूर्वम् आसन् तु देवाः एव, परन्तु अन्यायं कृतवन्तः, अन्यायः नाम अधर्मं कृतवन्तः, अतः भ्रष्टाः जाताः। अतः अधुना एते दानवाः सन्ति। अत एव पूर्वदेवाः इत्यपि व्यवहारः अस्ति दानवानां कृते। अतः साक्षात् कस्यचित् राक्षसः इति न वक्तव्यं। यदि यः भाषां न जानाति परन्तु तस्मिन् राक्षसत्वं दृश्यते, तर्हि तस्य कृते एवं यदि कोऽपि संस्कृतज्ञः वदति, अरे भवान् तु पूर्वदेवः अस्ति, तर्हि सः भ्रान्तिं प्राप्नुयात्। अरे कोई पता नहीं, कोई विशेष कोई देवता होगा जो मुझे बोल रहा है कि पूर्वदेव, परंतु तस्य अर्थः अस्ति राक्षसः। व्यङ्ग्यार्थं वदामि। अग्रे किमस्ति? अग्रे किं कथयति? सुस्वादिसमासः। सुरद्विषः सुरान् द्विषन्ति। नाम सुराः ये सन्ति तान् प्रति द्वेषभावं स्थापयन्ति ये ते। तर्हि सुर इति उपपदे सति द्विष अप्रीतौ इति धातोः सत्सु द्विष दुः दुः जिनि राजामुपसर्गेऽपि क्विप् इति सूत्रद्वारा क्विप् इति प्रत्ययः क्रियते। सम्यक्। क्विपः सर्वलोपः भवति। सुरद्विष इति मूलशब्दः सिद्धः भवति। सूरद्विट् सूरद्विड् इति प्रथमविभक्ते एकवचने रूपद्वयं भवति, द्विवचने सूरद्विषौ, बहुवचने सूरद्विषः इति रूपं भवति। समीचीनं। तर्हि एतानि नामानि भवन्ति असुराणाम्। तर्हि किमर्थम् अत्र स्वर्गवर्गे तेषां वर्णनम् इति चेत् कदाचित् एतेपि पूर्वदेवाः एव भवन्ति स्म, अथवा देवानां विरोधपक्षे एते तिष्ठन्ति, अतः एतेषाम् अत्र उपन्यासः कृतः। वस्तुतः व्याख्याता तु अत्र अन्यदेव कथयति किमपि। पश्यन्तु, यद्यपि पातालवासित्वेन पातालवर्गे वक्तुं युक्ताः, नाम अग्रे पातालवर्गः एकः अस्ति, तत्रैव एते वक्तव्याः, तथापि देवविरोधित्वेन बुद्ध्युपारोहाद् इहैव उक्ताः। नाम देवैः सह एतेषां विरोधः भवति, अतः
देवानां यथा प्रसङ्गः भवति तदा एतेषामपि प्रसङ्गः भवत्येव। अतः एवं रीत्या बुद्धौ उपारोहविशेषः क्रियते। बुद्धौ देवाः आगताः चेत् दानवाः अपि बुद्धौ आरूढाः भवन्ति। यत्र देवचर्चा भवति तत्र देवः, तर्हि देवविरुद्धः दानवः अथवा तेषां देवासुरसङ्ग्रामकथा अथवा यत्किमपि भवति, बुद्धौ एवं उपारोह विशेष नाम एका कल्पना, एका अवधारणा क्रियते अथवा एका अवधारणा विशेषः क्रियते, तत्कारणात् ते अत्रैव उक्ताः भवन्ति इति एषः तर्कं प्रस्तुवति अत्र। अन्यः अपि तर्कः भवितुमर्हति, तथा तर्कः भवितुं नार्हति इति न कथयामि, सामान्यतया इदमत्र विचार्यते इति। असुरनामानि पठितानि, अग्रे बुधस्य नामानि वदिष्यति एषः। एतेन ज्ञायते एषः, एतेन वदन्ति केचन यत् एषः बुद्ध मतावलम्बी आसीत्, अमरकोशकारः, परन्तु तथा नासीत्। एषः तु वस्तुतः कोऽपि किमपि वक्तुं न शक्नोति यत् एषः एतस्य धर्मस्य अवलम्बी आसीत्। कथं किमपि वा भवतु, संस्कृताय तु उत्तमं कार्यं कृतवान्, तदेव खलु अपेक्षितम्, अन्यत् किम्। अन्यः पठिते अद्यतनपाठ्यांशे प्रश्नः अस्ति चेत् पृच्छन्तु, अन्यथा वयं पाठस्य मङ्गलमुखेन उपसंहरणं कुर्मः। महोदय महोदय हाँ जी। असुर इति यः अण् प्रत्यय विहितः महोदय, अण् इति स्वार्थे महोदय? असुर शब्दात् आम् स्वार्थे भवति अण् प्रत्ययः, प्रज्ञादिभ्यश्च इति तदनन्तरं सूत्रेण। अस्तु, तदनन्तरं महोदय यस्य इति सूत्रेण कार्यं कृत्वा आसुर इति लभते? सत्यम्, आसुर अण्, असुर अण् आदिवृद्धि, आसुर अ, यस्य इति चैतन्येन रेफोत्तरवर्तिनः अकारस्य लोपः आसुर इति सिद्ध्यति। धन्यवादः महोदय। एते सर्वे शब्दाः पुल्लिङ्गे? प्रथमं तद्धितेषु वचमारः इत्यनेन आदिवृत्तिः, हा, तदपि अस्ति, अनन्तरमेव तद्धितेष्वचामादेतेन आदिवृद्धिरपि भवति। एते सर्वे शब्दाः पुल्लिङ्गे महोदय? आम्, पुल्लिङ्गे एव सन्ति महोदय, अस्तु अस्तु महोदय, धन्यवादः। साहचर्यात्। अस्तु महोदय। तर्हि मङ्गलं कुर्मः, समारोपं च कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। एवञ्च अमरकोशग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य 12 एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।